नारायणा अखिलगुरो भगवन्नमस्ते नारायणीयम् दर्शकम् तिरुपति एर्वासाः इर। सुरवनिताप्तदिव्यमाल्यम् चक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिदे शशापशक्रम् ीस्तुरितर देवतां स जानाम् चापेन प्रदिद चरेद निर्झरेन्द्रे देवेष्वप्य सुरजितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवा निर्वाणप्रभवः समम् भवन्तमापुः ब्रह्माद्यैः स्तुतमहिमा चिरं ददानीम् प्रादृश्यन् वरदपुरः परेण धाम्ना हे देवा दिदिजकुलैर्विधाय सन्धिम् पीयूषम् परिमददेदि पर्यशास्त्वम् सन्तानम् कृतवधि दानवै मन्दानं नयदि मदेन मन्दराद्रिम् भ्रष्टेस्मिन् भदरमिवो द्वहङ्गकेन्द्रे सद्यस्त्वं विनिहितवान् पयः पयोदौ आथाय द्रुतमदवासुकीं वरत्रा पादौदौ विनिहित सर्वबीजले प्रारब्धे मदनविदौ सुरासुरैस्तैः भुजगमुके अकरो सुरारी चुब्दाद्रौ चुविदचलोदरे तदानीम् दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु विदितदमेषु तत्प्रियैषी प्राणैषीः कमडतनुम् कठोरपृष्ठाम् वत्स्रादि स्थिरतरकर्परेण विष्णो विस्ताराद् परिगदलक्षयोचनेन अम्बोदेः उहरगदेन वक्ष्मणा त्वम् निर्मग्नम् चिरिधरनाथमुन्निनेथ उन्मग्ने जडिरितराधरादरेन्द्रे निर्मे दुर्दृढमिह सम्मदेन सर्वे आविष्यद्धृदयगणेऽपि सत्पराजे वैवश्यम् परिशमयन् अविवृतस्तान् उत्थामभ्रमणजवो न मद्गिरीन्द्रन्यस्तैक स्थिरधरहस्तपङ्गजम् त्वाम् अभ्रान्दे विनिगिरिशादय प्रमोदाद् उद्भ्रान्दा नुनु गुरुपात पुष्पवशाः भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदा ते। कारुण्या किल ते वाकाः प्रावश्यन्न दैत्यसङ्गान् उद्भ्राम्यत् बहुदिमिनक्रचक्रवाले तत्राब्धौ चिरमदितेऽभि निर्विकारे हेगस्त्वम् करयुग कृष्ट सर्पराजः सम्राजन् पवनपुरेश पाकिरोघाद् नारायणा अखिल गुरो भगवन् नमस्ते हरे कृष्णा गुर्वायुरप्पा नारायण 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 सर्वत्र गोविन्दनाम सङ्कीर्तनम् गोविन्दा गोविन्द